तव मन्त्रकृतो मन्त्रैर्दूरात् प्रशमितारिभिः प्रत्यादिश्यन्त इव मे दृष्टलक्ष्यभिदशराः हविरावर्जितं होतस्त्वया विधिवदग्निषु वृष्टिर्भवति सस्यानामवग्रहविशोषिणाम् पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम् त्वयैव चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धाः कथं न स्युः सम्पदो मे निरापदः। किन्तु वध्वां तवैतस्यामदृष्टसदृशप्रजम् न मामवति सद्वीपा रत्नसूरपि मेदिनी नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः न प्रकामभुजश्राद्धे स्वधासङ्ग्रहतत्पराः मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णमुपभुज्यते सोऽहमिज्याविशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्चाप्रकाशश्च लोकालोक इवाचलः लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिः शुद्धवंश्या हि परत्रेह च शर्मणे तया हीनं विधातर्मां कथं पश्यन्न दूयसे सिक्तं स्वयमिव स्नेहात् वन्ध्यमाश्रमवृक्षकम् असह्यपीडं भगवन् नृणमन्त्यमवेहि मे अरुन्तुदमिवालानम् अनिर्वाणस्य दन्तिनः तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेऽर्थे त्वदधीना हि सिद्धयः इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रमृषिस्तस्थौ सुप्तमीन इव ह्रदः सोपश्यत्प्रणिधानेन सन्तते स्तम्भकारणम् भावितात्मा भुवो भर्तुः अथैनं प्रत्यबोधयत् पुरा शक्रमुपास्थाय तवोर्वीं प्रति यास्यतः आसीत् कल्पतरुच्छायामाश्रिता सुरभिः पथि इतः पूर्वं दिलीपः कुशलप्रश्नं पृष्टस्य वसिष्ठस्य गुरोः समाधानं कथयन् स्वराज्ये सर्वं कुशलमिति वर्णयन् दैव्याः मानुष्याश्च आपदः निवारणे भवतः सत्वे सर्वमपि शिवमेव सर्वमपि कुशलमेव इति पूर्वश्लोके प्रतिपादितवान्। अस्मिन्नपि श्लोके मानुषीणाम् आपदां प्रतीकारम् अथवा नाशं दूरीकरणं वा स्वयं वसिष्ठः स्वतपोबलेन करोति स्म इति वर्णयति। तव मन्त्रकृतो मन्त्रैर्दूरात् प्रशमितारिभिः
प्रत्यादिश्यन्त इव मे दृष्टलक्ष्यभिदशराः। महोदय अन्यत् पीपीटी दृश्यते अत्र। एवं कथं भवति तत्? इदानीमपि न दृश्यते वा? तत्र कस्यापि PhD अथ चतुर्थाध्यायः इति तदेव दृश्यते वा? अत्र मिनिमैस् कृतवान्, तथापि पुनः स्टाप् कृत्वा पुनः करणीयं भवेत्। इदानीम् आगतम्। आम्। तद् मिनिमैस् क्रियते चेत् नागच्छति इति भाति। ओके। तव मन्त्रकृतः मन्त्रैः दूरात् प्रशमितारिभिः प्रत्यादिश्यन्ते इव मे दृष्टलक्ष्यभिदः शराः। तव तव ते युवयोः वां युष्माकं वः इति षष्ठे एकवचनं। मन्त्रकृतः मन्त्रं करोति इति मन्त्रकृत्। उपपदसमासः कृदन्तशब्दः षष्ठे एकवचनमस्ति। मन्त्रैः अकारान्त पुल्लिङ्गः तृतीया बहुवचनं। दूरात् अकारान्त नपुंसकः पञ्चम्येकवचनं। प्रशमितारिभिः इकारान्त पुल्लिङ्गः तृतीया बहुवचनं। प्रशमिताः अरयः यैः ते मन्त्राः, अतः प्रशमितारिभिः मन्त्रैः इति अर्थः। प्रत्यादिश्यन्ते प्रति उपसर्गः आ उपसर्गः। दिश धातुः दिशति, तस्य कर्मणि लटि बहुवचने आदिश्यते आदिश्येते आदिश्यन्ते। इव इति अव्ययं मम मे आवयोः नौ अस्माकं नः इति षष्ठे एकवचनं। दृष्टलक्ष्यभिदः दृष्टलक्ष्यभिद् इति दकारान्त पुल्लिङ्गः प्रथमा बहुवचनं। शर इति आकारान्त पुल्लिङ्गः प्रथमा बहुवचनं। दृष्टञ्च तल्लक्ष्यं दृष्टलक्ष्यं दृष्टलक्ष्यं भिन्दन्ति इति दृष्टलक्ष्यभिदः। उपपदसमासः कृद्वृत्ति। शर इति आकारान्त पुल्लिङ्गः प्रथमा बहुवचनम्। अन्वयः दूरात् मन्त्रकृतः तव प्रशमितारिभिः मन्त्रैः मे दृष्टलक्ष्यभिदः शराः प्रत्यादिश्यन्ते इव। दूरात् दूरात् इत्युक्ते विप्रकृष्टात्। परोक्षे एव मन्त्रकृतः मन्त्रद्रष्टुः जप्यद्रष्टुः यः मन्त्रं जानाति तादृशस्य तव वसिष्ठस्य प्रशमितारिभिः शत्रुनाशकैः मन्त्रैः जप्यैः मम दिलीपस्य दृष्टलक्ष्यभिदः प्रत्यक्षं लक्ष्यं टार्गेट प्रत्यक्षं लक्ष्यं भेत्तुं समर्थाः शराः बाणाः प्रत्यादिश्यन्ते निराक्रियन्ते इव यथा इति उत्प्रेक्षालङ्कारः अत्र अस्ति। दूरात् परोक्षे एव मन्त्रद्रष्टुः वसिष्ठस्य मन्त्रैः शत्रुनाशकैः मन्त्रैः शत्रवः दूरीकृताः। अतः मम शराणां बाणानां किं कार्यम् इत्युक्ते मम बाणास्तावत् प्रत्यक्षं लक्ष्यमेव भेत्तुं समर्थाः। प्रत्यक्षतया शत्रुः यदि पुरतः आयाति तदा एव शत्रून् मारयितुं नाशयितुं समर्थाः मम बाणाः। परन्तु भवान् वसिष्ठः मन्त्रद्रष्टा वर्तते। परोक्षेणैव स्वतपोबलेनैव भवान् मम राज्ये शत्रुः कः आपत्तिः का आयास्यति एतत् सर्वं परोक्षे एव दृष्ट्वा मम शत्रून् भवान् दूरीकरोति। अतः मम बाणानामपि किमपि कार्यं नास्ति। यतोहि मन्त्रद्रष्टुः भवतः मन्त्रैः परोक्षे एव मम शत्रवः दूरीकृताः। ते प्रत्यक्षतया कथम् आगच्छन्ति?
प्रत्यक्षतया यदि आगच्छन्ति चेदेव मम बाणानां कार्यं। यतोहि बाणास्तावत् दृष्टं लक्ष्यमेव भेदितुं समर्थाः। अतः परोक्षे एव भवता शत्रवः दूरीकृताः मम, तर्हि प्रत्यक्षतया शत्रून् नाशयितुं ये समर्थाः मम बाणाः तेऽपि इदानीं निराकृताः, यतोहि तेषां कार्यं नास्ति। अतः याः मानुष्यः आपदः शत्रुभिः क्रियन्ते ताः आपदः एव न सन्ति, यतोहि परोक्षेण एव मम शत्रवः भवता दूरीकृताः, मन्त्रद्रष्ट्रा भवता दूरीकृताः। तर्हि प्रत्यक्षतया शत्रवः एव न सन्ति, तर्हि प्रत्यक्षतया दृश्यमानान् शत्रून् मारयितुं समर्थानां बाणानामपि इदानीं प्रयोगः नास्ति इति मानुषीणाम् आपदां निराकरणं वसिष्ठेन क्रियमाणं तपोबलेन क्रियमाणं वर्णितवान्। एवमेव दैवीनाम् आपदां निराकरणमपि इदानीं वर्णयति। दैव्यः आपदः काः इति चेत् अनावृष्टिः, अतिवृष्टिः, रोगपीडा एवं दैवी आपद् भवति। हविरावर्जितं होतस्त्वया विधिवदग्निषु वृष्टिर्भवति सस्यानामवग्रहविशोषिणाम्। हविः आवर्जितं होतः त्वया विधिवत् अग्निषु वृष्टिः भवति सस्यानाम् अवग्रहविशोषिणाम्। हविः हविष् इति शकारान्त नपुंसकः प्रथमैकवचनं वर्तते। आवर्जितम् इति अकारान्त नपुंसकः प्रथमैकवचनं वर्तते। होतः इति संबोधनं, हे होतः। होतृ इति ऋकारान्त पुल्लिङ्गः प्रथमैकवचनं। होता होतारौ होतारः, हे होतः हे होतारौ हे होतारः एवं रूपेण। त्वया इति त्वया युवाभ्यां युष्माभिः इति तृतीया। विधिवत् इति अव्ययम्। अग्निषु, अग्नि इति इकारान्त पुल्लिङ्गः सप्तमी बहुवचनं। वृष्टिः इति इकारान्त स्त्रीलिङ्गः प्रथमैकवचनं। भवति इति क्रियापदं। सस्यानां, सस्य इति आकारान्त नपुंसकः षष्ठी बहुवचनं। अवग्रहविशोषिणाम्, अवग्रहविशोषिन् इति नकारान्त पुल्लिङ्गः षष्ठी बहुवचनं। अवग्रहम्, अवग्रहस्य विशोषिणः अथवा अवग्रहं विशोषयितुं शीलं येषाम् इति वा तत्र विग्रहः कर्तुं शक्यते। अथवा अवग्रहेण विशोषिणः, अवग्रहविशोषिणः इति तृतीया तत्पुरुषः अपि शक्यते। विधिना तुल्यं विधिवत् इति तत्र अव्ययम्। एवञ्च अवग्रहः इत्युक्ते अवग्रहो वर्षप्रतिबन्धे, अवेग्रहः वर्षप्रतिबन्धे इति तत्र अवग्रहशब्दः। वृष्टिर्वर्षं तद्विघाते अवग्राः अवग्रहौ समौ इति अमरः अस्ति। अवग्रहः इत्युक्ते वृष्टेः अभावः, दुर्भिक्षं, वृष्टेः अभावः इत्यर्थः। महोदय, तत्र लेखने यत् लिखामः अवग्रह, सः कुतः आगच्छति? सः भिन्नः। सः अकारस्य सूचकः अस्ति। अवग्रह चिह्नं वेदेषु अथवा व्यवहारे यः अवग्रहः अस्ति, सः अवग्रहः इत्युक्ते एस् इति चिह्नं लिख्यते, अकारस्य सूचको भवति। अत्र अवग्रहः इति वृष्टिप्रतिबन्धः, नाम वृष्टि अभावः, अत्र अवग्रहशब्दस्य अर्थः। अस्तु महोदय क्षम्यताम्, अत्र मम सन्देहः वर्तते बहुकालात्। चिह्नं वा चिह्नं वा बहु जनाः
चिह्नम् उभयथापि इति उच्चारणं एव कुर्वन्ति, उभयथापि उच्चारणं कुर्वन्ति। ब्रह्म अस्तु। ब्रह्म, हा, प्रदेशभेदेन उभयथापि उच्चारणमस्ति। ब्रह्म करेक्ट्। ब्रह्म, मध्याह्न मध्याह्नः, हा, उभयथापि प्रयोग केवलं तत्र हकार हकार संबद्ध विषये, हकार मकार हकार नकार विषये एव एवं प्रथमं वयं ह कृत्वा एव नकारं वयं दद्मः किल महोदय? चिह्नम् उभयथापि इति। अस्ति। ब्रह्म ब्रह्म इत्यपि अस्ति। ब्रह्म मध्याह्न ब्रह्म। मध्याह्न, हा, केवलं तत्रैव। प्रकृति विकृति टैप् महोदय, प्रकृति विकृति इति वदामः तादृशं। हा, केवलं विकृति इत्युक्ते प्राकृतिक भाषा एवमेव। एवं। व्यवहारप्रभावात् हा, केवलं अस्य विषये एव एवं व्यत्यासः। अतः बहुत्र बहुधा ब्रह्म इति उच्चारणं कुर्वन्ति। यतोहि संस्कृते यद् यथा लिख्यते यथा उच्चार्यते तथैव लेखनमपि भवति इति कृत्वा ब्रह्म मध्याह्न इत्येव उच्चारणं कुर्वन्ति बहवः। क्वचित् तत्र कोऽपि तत्र कोऽपि नियमः अस्ति वा श्रीमन्? न, उच्चारणे तथा कोऽपि नियमः नास्ति। इदानीं हकार चिह्नं सम्यक् वा महोदय? और चिह्नं चिह्नम् अपि समीचीनमेव, चिह्नम् इत्यपि समीचीनमेव मम व्यवहारे। परन्तु लेखने तावत् हकारः एव आदौ भवति, अनन्तरं नकारः। अतः व्यवहारे तावत् उभयथापि अस्ति, परन्तु लेखने केवलं हकार नकार हकार मकारयोर्विषये एव एवं व्यत्यासः व्यवहारे श्रूयते। अतः उभयथापि अस्माभिः प्रयुज्यते धन्यवादः। लौकिकप्रभावेण। आचार्य, हा, अत्र केरलेषु एक रियालिटी शो आसीत् दूर नाम एक चैनल मध्ये। तदानीम् अस्माकं विद्यालयात् वयं गतवन्तः। तदानीं ब्रह्म इति उच्चारणं कृतं। तन्मध्ये बहु वार्तालापमपि जातं। ब्रह्म इत्येव वक्तव्यमिति तैः अवदत्। अन्यत् नो चेत् दोषः अस्ति इति, नियमः अस्ति इति अवदत्। तेन कारणेन मया पृष्टं। नियमः कः इति, कुत्र इति नियमः कोऽपि अस्ति वा इति तदेव आवश्यकं। न उक्तं। तदेव नियमः, अन्यत् एतत् साधु न इति अवदत्। तदेव नाम रियालिटी संस्कृते। शो आसीत्। समीचीनं। संस्कृत अध्यापकः एव उक्तवान्। तद् नियमः कः इत्येव ज्ञातव्यं, तदेव मुख्यमस्ति। नियमः अस्ति इति सर्वे वदन्ति, परन्तु नियमः कः? छात्राः न पृष्टाः, तेषां भयम् आसन्। ओहो, एवं वा। महोदय, तत्र अन्य प्रादेशिकभाषासु वयं प्रकृति भाषा एवमेव विकृति एवम् अस्ति किल, तादृशं संस्कृते अपि अस्ति वा? यथा तेलुगु भाषायां भवतु, सर्वदा ग्रान्थिकभाषा इति पृथक् अस्ति, व्यावहारिकभाषा तत्र बहु व्यत्यासं डिफरेन्स् भवति। तादृशं संस्कृते अपि अस्ति वा? संस्कृतेपि व्यावहारिकभाषा ग्रान्थिकभाषा इति अस्ति। यतोहि विलेज् मध्ये ये व्यवहरन्ति तादृशं संस्कृते अपि अस्ति वा? परन्तु व्याकरणनिष्ठाः एव शब्दाः भवन्ति। नाम लौकिकभाषा वा भवतु ग्रान्थिकभाषा वा भवतु, संस्कृते तावत् व्याकरणनिष्ठशब्दाः एव भवन्ति। केवलं शैल्यां पदप्रयोगे व्यत्यासो भवति। ग्रान्थिकभाषायां वयं विचिन्त्य समस्तपदादिकं लिखामः, परन्तु व्यावहारिकभाषायां सुलभतया सरलक्रियापदानि अथवा सरलशब्दानि एव प्रयुञ्ज्महे। तावानेव भेदः, न तु व्याकरणविषये। इदानीं मातृभाषायां किं भवति? प्राचीनतेलुगुभाषा, आधुनिकतेलुगुभाषा इति सुतरां भेदः अस्ति। तत्र पदान्येव भिन्नानि भवन्ति। अत्र पदानि भिन्नानि नाम व्याकरणतः धातुतः एव निष्पन्ना एव शब्दाः भवन्ति। परन्तु कदाचित् आधुनिक सन्दर्भमनुसृत्य
केचन शब्दाः सृष्टा भवन्ति, यथा इदानीं व्यजनम् इति शब्दः अस्ति अथवा सङ्गणकमिति शब्दः अस्ति। पुराकाले एतादृशशब्दाः नासन्। सङ्गणकमिति कदाचित् महोदय। अन्यस्मिन् अर्थे प्रयुज्येत, परन्तु व्याकरणनिष्ठः एव शब्दः। अतः यदा पौर्णमी अस्ति महोदय, पौर्णमी विकृति कथं भवति, पुन्नमी भवति तेलुगु भाषायां। सो दट् इस् केवलं व्यावहारिकभाषायां एवमेवं तदेव व्यावहारिकभाषायामेव तथा भवति। संस्कृते तावत् पूर्णिमा पूर्णिमा एव, द्वपौर्णमासी एवं वा। अतः व्याकरणनिष्ठ संस्कृते एकं गीतमस्ति किल, ओतो ओतो मोहनकेतो कुनुक यातोऽसि आहूतोऽसि, तत्रापि प्राकृतरीत्या एव शब्दाः किल, व्याकरण अधिष्ठितं नास्ति किल। नाम गीतेषु आधुनिकभावमपि मनसि निधाय कदाचित् कुर्वन्ति, आलापादिकं कदाचित् मध्ये शब्दादिकं योजयन्ति। व्यावहारिकभाषायाः शब्दान् स्वीकृत्य मध्ये मध्ये योजयन्ति। गीतेषु अपि वयं पश्यामः खलु, अद्यत्वेपि अनुवादाः भवन्ति। हिन्दी भाषातः वार्तावल्यादिषु वयं पश्यामः, तत्र कदाचित् अत्यन्तं व्यावहारिकप्रादेशिक शब्दानपि योजयन्ति। अतः तत्र सर्वथापि 100% व्याकरणनिष्ठाः एव भवन्ति इति नास्ति। मिक्स्ड् न भवति किल महोदय, तद् लैक् हिन्दी यदि वयं लैक् स्वीकुर्मः चेत् प्रादेशिकभाषायाः मिक्स् अपि भवति, परन्तु संस्कृते आभारतम् एकमेव अस्ति किल, तादृशं तत्र तेलुगुभाषायाः प्रभावः वा अथवा अन्यप्रभावः न्यूनमेव नास्ति वस्तुतः नास्ति। परन्तु इदानीं सर्वं किञ्चित् मिश्रीकृत्य अवगमनसौकर्याय तथा जनाः कुर्वन्ति, परन्तु व्याकरणनिष्ठप्रयोगाः एव संस्कृते वर्तन्ते। अतः एव संस्कृतम् आधुनिकं संस्कृतं प्राचीनं संस्कृतम् इति तत्र व्याकरणरहितं नास्ति, केवलं पदप्रयोगे शैल्यां व्यत्यासः। कठिनपदप्रयोगाः न क्रियन्ते, सामान्यशब्दाः प्रयुज्यन्ते। इदानीम् अस्ति वर्तते भवति इति वदामः, तदापि आसीदेव, परन्तु तस्मिन् काले किञ्चित् विशिष्टक्रियापदानि प्रयुज्यन्ते स्म सामर्थ्यानुसारम्। अद्यत्वे न्यूनानि, वयम् अधिकतया कृदन्तप्रयोगान् कुर्मः, यतोहि अधिकतया क्रियापदानि न जानीमः, तावदेव व्यत्यासः। अपि तु सर्वेपि शब्दाः धातुतः अथवा संस्कृतशब्दादेव निष्पन्नाः, आधुनिकाः अपि। अतः संस्कृतं तथैव जीवति। परन्तु प्रादेशिकभाषासु भिन्नभाषाणां शब्दानां प्रयोगाः तत्र मिश्रिताः। तेन कारणेन वस्तुतः मूलतेलुगुभाषा का, आधुनिकी तेलुगुभाषा का इति ज्ञातुं कष्टं भवति। कारणम् एतदेव, तत्र परिनिष्ठितं व्याकरणं नास्ति। अतः अन्यभाषायाः शब्दानां प्रयोगाधिक्यं भवति चेत् तर्हि तेलुगुभाषा शब्दो वा अन्यभाषाशब्दो वा इति कालान्तरे जनैः न ज्ञायते। यतोहि तत्र अस्मात् धातोः, तेलुगुधातोः निष्पन्नः अयं शब्दः इति वक्तुं न शक्यते। परन्तु संस्कृते तावत् तथा नास्ति। सर्वे शब्दाः धातुजन्याः इति मूलं तत्र धातवः भवन्ति। अतः विशिष्य तत्र मूलपर्यन्तं वयं गन्तुं शक्नुमः। एतत् सौकर्यमस्ति संस्कृते, अन्यत्र तथा नास्ति इति कृत्वा तत्र भाषाप्रवाहे परिवर्तनम् आगतमस्ति। Mahodaya, is it because with this word vanhi, when we associate ha with any other vyanjana, hya, bahya, we pronounce ha first, but only when we are using with anunasika, brahma, is it because of that we use the anunasika first and ha later? After nakara. After nakara, because when we pronounce bahya and such words where it is not anunasika, ha is pronounced first, and the next letter
is pronounced later, the complete letter. Ha, which is the halanta there. But in Vanhi and Brahma cases, we are having Anunasika. So though Ha is the halanta there, the Ma is first pronounced, then Ha is pronounced later. Is it so? तदेव वक्तव्यम् अनुनासिकवर्णः अस्ति इति मकारः वह्नि नकारः एव खलु महोदय वह्नि खलु तदेव वह्नि वह्नि अपि उभयथापि अस्तु प्रयोगः अस्ति खलु वह्नि वह्नि उभयथापि अस्ति तदेव हकारमकारयोर्विषये एव एवं पाठभेदः अन्यत्र नास्ति ह्यः आह्लादकः हला तत्र आह्लादकः इति आह्लादकः इति आह्लादकः इति नास्ति आह्लादकः इति एवं केवलं हकार मकार हकार नकारयोः केषुचित् शब्देष्वेव सर्वत्र नास्ति एवं पाठभेदः संस्कृतेपि श्रूयते परन्तु व्याकरणसूत्रं Even with किमपि the नास्ति nakara, गृह्णामि, even with the nakara, anunasika. तत्रापि गृह्णामि गृह्णामि तत्र एवं गृह्णामि एवं तत्रापि पाठभेदः तदेव अनुनासिके परे एवं क्वचित् व्यत्यासः उच्चारणे क्रियते तत्र पाणिनिसूत्रं किमपि नास्ति हकारात् अनन्तरमेव नकारः अथवा नकारात् पाणिनिशिक्षायामपि एवं नास्ति नकारात् अनन्तरं हकारः एवं तत् एवं मौखिकपाठे अयं भेदः आगतः अस्ति तत्रापि गृह्णामि इति प्रयोगं कुर्वन्ति महोदय परन्तु अस्माकं परम्परा तु मौखिकपरम्परा एव अस्ति तर्हि तत्र पाठाः ये कुर्वन्ति वेदपाठं ये कुर्वन्ति तेपि उभयथा वदन्ति उभयथा एव वदन्ति तदेव अतएव प्रदेशभेदानुसारं ते उभयथा वदन्ति इदानीं नकार नकार मकार एवं नाम अनुनासिकपरत्वे कारस्य तत्र आदौ णकारम् अनन्तरं हकारम् अथवा मकारम् एवम् उच्चारयन्ति गृह्णामि ते इत्यपि वदन्ति गृह्णामि ते सुप्रजास्त्वाय इत्यपि वदन्ति उभयथापि श्रुतौ श्रूयते अस्तु अन्वयः एवमस्ति होतः त्वया अग्निषु विधिवत् आवर्जितं हविः अवग्रह विशोषिणां सस्यानां वृष्टिः भवति हे होतः हे अग्निहोत्रिन् वसिष्ठ त्वया वसिष्ठेन अग्निषु वह्निषु विधिवत् यथाशास्त्रम् आवर्जितं हुतं तर्पितं हविः हवनीयं द्रव्यम् अवग्रह विशोषिणां वृष्टेः अभावेन शुष्काणां सस्यानां धान्यानां वृष्टिः भवति पर्जन्यः भवति नाम हे वसिष्ठ गुरो भवता यथाशास्त्रं नाम विधिवत् यथाविधि अग्निषु या आहुतिः दत्ता वर्तते सा आहुतिः वृष्टिप्रदा भवति केषां कृते इत्युक्ते ये अथवा यानि सस्यानि वृष्टेः अभावेन शुष्कानि जातानि तेषां कृते वृष्टिप्रदानि भवन्ति नाम आहुतिः दीयते यज्ञयागादिकं क्रियते तेन इन्द्रादयः देवाः सन्तुष्टाः भवन्ति तेन ते वृष्टिं यच्छन्ति वृष्ट्या सस्य समृद्धिः भवति सस्य समृद्ध्या धान्यादिकं भवति एवं रूपेण विधिवत् नाम यथाशास्त्रम् आहुति दानेन यज्ञयागादिकरणेन भवता दत्ता आहुतिः सस्यानां कृते वृष्टिप्रदा भवति इत्युक्ते यज्ञयागादिना सन्तुष्टाः देवताः वृष्टिं यच्छन्ति येन देशे सुभिक्षं भवति
अतः मानुषी आपदपि नास्ति। यज्ञयागादिना भवता दैवी आपदपि निवार्यते, तपोबलेन मानुषी आपदपि भवता निवार्यते। अतः पूर्वोक्त प्रकारेण निरापदः मम आपदः एव न सन्ति इति पूर्वश्लोके उक्तवान्। भवति सति आपदः न सन्ति। काः आपदः इत्युक्ते मानुष्यः आपदः, दैव्यः आपदः। ततः मम राज्ये सर्वं कुशलमेव इत्यर्थः। पुनश्च प्रजानां विषये अपि वदति। प्रजाः अपि सन्तुष्टाः सन्ति। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। पुरुषायुषजीविन्यः निरातङ्काः निरीतयः यन्मदीयाः यत् मदीयाः प्रजाः तस्य हेतुः त्वद्ब्रह्मवर्चसम्। पुरुषायुषजीविन्यः, पुरुषायुषजीविनी इति ईकारान्तस्त्रीलिङ्गशब्दः, प्रथमा बहुवचनं। पुरुषस्य आयुः पुरुषायुषं, पुरुषायुषं जीवितुं शीलम् आसां ताः इति पुरुषायुषजीविन्यः। उपपदसमासः कृद्वृत्तिः। निरातङ्काः, आतङ्केभ्यः निर्गताः अथवा निर्गताः आतङ्काः याभ्यः ताः इति बहुव्रीहिः अपि वक्तुं शक्यते। एवं निर्गताः ईतयः बाधाः अथवा ईतिभ्यः निर्गताः इति गतिसमासः। आतङ्केभ्यः निर्गताः, ईतिभ्यः निर्गताः। ईतिः इत्युक्ते बाधा, बाधारहिताः भयरहिताः इत्यर्थः। यत् इति अव्ययं मदीयाः, मम सम्बद्धाः मदीयाः, तत्र तद्धितान्तः शब्दः। अकारान्त आकारान्तस्त्रीलिङ्गः प्रथमा बहुवचनं। प्रजाः इति आकारान्तस्त्रीलिङ्गः प्रथमा बहुवचनं। तस्य इति जानन्ति हेतुः इति उकारान्तपुल्लिङ्गः प्रथमैकवचनं। त्वद्ब्रह्मवर्चसं, ब्रह्मणः वर्चः ब्रह्मवर्चसं। तव ब्रह्मवर्चसं, तव ब्रह्मवर्चसम् इति षष्ठी तत्पुरुषसमासः। मदीयाः प्रजाः पुरुषायुषजीविन्यः निरातङ्काः निरीतयः यत् तस्य हेतुः त्वद्ब्रह्मवर्चसम्। मदीयाः प्रजाः नाम मम सम्बद्धाः प्रजाः, मम राज्ये विद्यमानाः प्रजाः जनाः पुरुषायुषजीविन्यः, पुरुषस्य आयुः एतावद् इति शास्त्रेण यत् सामान्यतः सर्वेभ्यः निश्चितमस्ति। जीवेत शरदः शतम् इत्यादि वाक्यानि यथा सन्ति। 100 वर्षाणि इति मनुष्याणाम् आयुः यत् सामान्यतः निर्दिष्टमस्ति, तादृशम् आयुः सम्पूर्णतया जीवितुं योग्याः मम प्रजाः। किमर्थमिति चेत् भयरहिताः, निरातङ्काः, पुनः निरीतयः, बाधारहिताः, उपद्रवरहिताः सन्ति। एतस्य कारणं किं? मम प्रजाः सम्पूर्णवर्षाणि सुखेन समृद्ध्या जीवन्ति इत्यत्र कारणं किम् इति चेत् तस्य तादृशस्य सर्वस्य कारणं हेतुः त्वद्ब्रह्मवर्चसं, भवतः ब्रह्मतेज एव, भवतः तपोबलमेव इति तत्र वदति। इत्युक्ते भवतः ब्रह्मवर्चसेन, भवतः तपोबलेन मम राज्ये सर्वाः प्रजाः भयरहिताः सन्ति, उपद्रवरहिताः सन्ति। अतः 100 वर्षाणि जीवितुं ताः प्रजाः समर्थाः वर्तन्ते इति दिलीपः वसिष्ठस्य
महत्त्वम् अथवा ब्रह्मतेजस्त्वं तत्र प्रतिपादयति। एवमेव अन्ततो गत्वा अन्तिमतया सः वदति, एवं रूपेण तपोबलेन वसिष्ठः सर्वतः दिलीपस्य राज्यं रक्षति, अतः सर्वं सुखमयमेव इति वदति। वसिष्ठस्य कृपया सर्वं सुखमयमेव इति। त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धाः कथं न स्युः सम्पदो मे निरापदः। त्वया एवं एवमिति अव्ययं त्वया इति जानन्ति। चिन्त्यमानस्य अकारान्त पुल्लिङ्गः षष्ठे एकवचनं, चिन्त्यते इति चिन्त्यमानस्य, गुरुणा तृतीये एकवचनं, ब्रह्मयोनिना ब्रह्मायोनिः यस्य सः, वसिष्ठः ब्रह्मणः मानसपुत्रः, अतः ब्रह्मयोनिः इति वसिष्ठः। सानुबन्धाः अनुबन्धैः सह वर्तन्ते, सानुबन्धाः अत्र बहुव्रीहि समासः। कथम् इति अव्ययं, न इति अव्ययं, स्युः इति स्यात् स्यातां स्युः इति लिङि बहुवचने असभूय धातुः। सम्पदः दकारान्तस्लिङ्गः प्रथमा बहुवचनं। निरापदः निर्गतः निर्गताः निर्गतः आपत्, निर्गतः आपद्भ्यः, निर्गतः आपद्भ्यः निरापत् इति, तस्य निरापदः इति षष्ठे एकवचनमस्ति। यतोहि निरापदः मे इति, मे इत्यस्य विशेषणमस्ति, अतः पुल्लिङ्गे वर्तते। निरापद् इति दकारान्त पुल्लिङ्गः षष्ठे एकवचनं। सम्पदः इति दकारान्त स्त्रीलिङ्गः प्रथमा बहुवचनमस्ति। अन्वयः एवमस्ति, ब्रह्मयोनिना गुरुणा त्वया एवं चिन्त्यमानस्य निरापदः मे सम्पदः सानुबन्धाः कथं न स्युः। ब्रह्मयोनिना ब्रह्मणः मानसपुत्रेण गुरुणा आचार्येण त्वया वसिष्ठेन एवं इत्थं चिन्त्यमानस्य अनुध्यायमानस्य आलोच्यमानस्य निरापदः आपत्तिरहितस्य मे मम दिलीपस्य सम्पदः सम्पत्तयः सानुबन्धाः नाम अविच्छिन्नाः निरन्तरम् अनुवर्तमानाः कथं केन प्रकारेण न स्युः न भवेयुः। ब्रह्मणः मानसपुत्रः भवान् गुरुः वसिष्ठः मम राज्यविषये एवं रूपेण चिन्तयति, तर्हि एवं रूपेण इत्युक्ते पूर्वोक्तप्रकारेण दैव्यः अपि आपदः न सन्ति, मानुष्यः अपि आपदः न सन्ति, अतः आपद्रहितस्य मम सम्पत्तयः अविच्छिन्नाः एव अनुवर्तन्ते, कथं वा न अनुवर्तेरन्। यतोहि आपदेव नास्ति, चौर्यं नास्ति, आक्रमणं नास्ति, दैवी आपद नाम वृष्टिबाधा नास्ति, मानुषी बाधा नास्ति, तर्हि का अपि आपत्तयः एव न सन्ति, तर्हि सम्पत्तीनां विच्छित्तिः कथं वा स्यात्। अतः निरन्तरतया सम्पदः अविच्छिन्नाः एव अनुवर्तन्ते, कापि बाधा नास्ति, अतः मम राज्ये सर्वमपि कुशलमेव इति तात्पर्यं सः अस्मिन् श्लोके वर्णितवान् वर्तते। अग्रे तर्हि आगमनस्य किं प्रयोजनं। राजा आश्रमं प्रति आगतवान् अस्ति, सर्वं कुशलमस्ति, तर्हि एवमेव एकवारं गत्वा आगच्छामः इति आगतवान् वा, तथा अस्माकं विरामो भवति एकवारं गृहं गत्वा आगच्छामः इति वत्, तथा दिलीपः वसिष्ठस्य आश्रमं प्रति गतवान् वा, एकवारं विरामं स्वीकृत्य
राज्यं मन्त्रिभ्यः दत्त्वा तथा अस्ति वा तथा नास्ति तर्हि आगमनस्य किं प्रयोजनम् इति कदाचित् मनसि प्रश्नः आयाति तस्य समाधानम् एवं कथयति इदानीं किन्तु वध्वां तव एतस्यामदष्टसदृशप्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी किन्तु वध्वां तव एतस्याम् अदृष्टसदृशप्रजं न माम् अवति सद्वीपा रत्नसूः अपि मेदिनी किन्तु इति अव्ययं वध्वां वधूः वध्वौ वध्वः वध्वामिति सप्तमी एकवचनं तव इति जानन्ति एतस्यामिति स्त्रीलिङ्गे सप्तमी एकवचनम् अदृष्टसदृशप्रजम् अकारान्तपुल्लिङ्गः द्वितीय एकवचनं न दृष्टा अदृष्टा अदृष्टा सदृशी प्रजा प्रजा स्यात् सन्ततौ जने इति अस्ति अतः अत्र प्रजा इत्युक्ते सन्ततिः सन्तानम् इत्यर्थः अदृष्टा सदृशी प्रजा यस्य सः अदृष्टसदृशप्रजः तम् अदृष्टसदृशप्रजम् इति बहुव्रीहिसमासः अस्ति द्वितीय एकवचनं न इति अव्ययं माम् इति द्वितीय एकवचनं मां मा आवाम्नो अस्मान्नः अवति अव रक्षणादिषु तत्र प्रीत्यर्थे वर्तते अवधातुः अवरक्षणादिषु अवरक्षणे इत्यत्र प्रसिद्धः सद्वीपा द्वीपैः सहिता सद्वीपा इति बहुव्रीहिसमासः तेन सहेति तुल्ययोगे इति सूत्रमस्ति तेन सूत्रेण रत्नसूः रत्नानि सूते इति रत्नसूः ऊकारान्त स्त्रीलिङ्गशब्दः प्रथमैकवचनम् अपि इति अव्ययं मेदिनी इति ईकारान्त स्त्रीलिङ्गः प्रथमैकवचनम् महोदय तत्र प्रजा इति एव बहुवचनं वा प्रजाः एव बहुवचनं वा प्रजा इति अपि बहुवचनं किल महोदय प्रजा इति प्रजा स्यात् सन्ततौ जने इति अस्ति प्रजाः इति बहुवचनं कदा जनाः इति अर्थे प्रयुज्यते बहुवचने तथा एकवचनेपि प्रयोगः अस्ति एव एकवचने प्रयोगः कदा इति चेत् सन्तानम् इत्यर्थे सन्तानं सन्ततिः प्रजा स्यात् सन्ततौ जने इति कोशः सन्ततिः सन्तानम् इत्यर्थे प्रजाशब्दस्य प्रयोगः अत्र वर्तते प्रजा इति एव प्रजाः न न प्रजा सदृशी प्रजा प्रजा इति सन्तानम् इत्यर्थः अतः अदृष्टा सदृशी प्रजा एकवचने अन्वयः एवमस्ति किन्तु तव एतस्यां वध्वाम् अदृष्टसदृशप्रजं मां सद्वीपा रत्नसूः अपि मेदिनी न अवति किन्तु सर्वं कुशलमस्ति तर्हि का समस्या इति चेत् परन्तु तव भवतः वसिष्ठस्य एतस्याम् अस्यां वध्वां नाम स्नुषायां सुदक्षिणायाम् अदृष्टसदृशप्रजम् आत्मनः सदृशीं सन्ततिम् अदृष्ट्वा नाम एतावत्पर्यन्तम् आत्मनः सन्तानम् अदृष्टवान् न दृष्टवान् अहम् अथवा न दृष्टवन्तं मां दिलीपं सद्वीपा इत्युक्ते सप्तद्वीपा वसुमती इति अस्ति खलु अतः सद्वीपा इत्युक्ते सप्तभिः द्वीपैः सहिता रत्नसूः अपि रत्नानि सूते वसुमती इति अस्ति वसूनि सन्ति अस्यामिति अतः तादृश रत्नवती अपि एषा मेदिनी इत्युक्ते पृथिवी मां न रक्षति तं न प्रीणाति किमर्थमिति चेत् सन्तानं नास्ति पृथिव्याः अपि चिन्ता वर्तते न केवलं मम कुतः इति चेत् मम मरणानन्तरम् उत्तराधिकारी कः एतां पृथिवीं कः वा पालयेत् कः वा रक्षेत् अतः पृथिवी अपि मां न प्रीणाति इति तात्पर्ये एतं श्लोकम् उक्तवान् अस्ति
यतोहि एतावत्पर्यन्तं सुदक्षिणायाम् आत्मसदृशः अथवा आत्मसदृशं सन्तानम् एतावता न दृष्टम्। अतः पृथिवी अपि मां न प्रीणाति अथवा न रक्षति, यतोहि एतस्य सन्तानं नास्ति। तर्हि अग्रे कः वा मां पालयेत्, अग्रे कः वा पृथिव्याः अस्याः उत्तराधिकारी भवेत् इति पृथिव्याः अपि चिन्ता वर्तते। अतः सा मां न प्रीणाति इति वर्णयति। न केवलं पृथिवी मां न रक्षति अथवा न प्रीणाति, अपि तु मम पूर्वजाः अपि दुःखेन पिण्डग्रहणं कुर्वन्तः सन्ति। नाम तस्य कल्पना एव। यतोहि पञ्चयज्ञाः भवन्ति, तत्र पितृयज्ञः अपि एकः अस्ति। ऋणं, पितृऋणम् इति एकं ऋणमस्ति। देवऋणं, ऋषिऋणं, पितृऋणम् एवम्। इदानीं सर्वेभ्यः ऋणेभ्यः अहं मुक्तः, केवलं पितॄणां ऋणं परित्यज्य। यतोहि मम अनन्तरं पितॄणां कृते पिण्डदानं, भोजनं को वा दद्यात्। अतः मम पुत्राभावे मम पूर्वजाः इदानीमेव पिण्डग्रहणं कुर्वन्तः सन्ति। इत्युक्ते इदानीं मया यत् पिण्डं दीयते तदेव संगृह्य स्थापयन्तः सन्ति। यतोहि मम अनन्तरं तु कोऽपि न ददाति भोजनं, तर्हि बुभुक्षिताः भवेयुः पूर्वजाः इति पीडां प्रतिपादयन्, स्वकीयपीडां प्रतिपादयन् मम पूर्वजाः अपि पिण्डग्रहणे, पिण्डसङ्ग्रहणे तत्पराः, नाम पिण्डग्रहणं कष्टेन कुर्वन्तः सन्ति इति अस्मिन् श्लोके वर्णयति। नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः न प्रकामभुजश्राद्धे स्वधा संग्रह तत्पराः। नाम यथेच्छं न खादन्तः सन्ति, किञ्चित् खादन्ति, अधिकं सङ्गृह्णन्ति। किमर्थमिति चेत् पुनः अग्रे अस्माकं कृते भोजनं दातुं कोऽपि नास्ति, यतोहि दिलीपस्य सन्तानं नास्ति इति। अतः नूनम् इति अव्ययं, मत्तः इत्यपि अव्ययं, परम् इति सामान्यं नपुंसकम् अकारान्तं, वंश्याः अकारान्त पुल्लिङ्गः प्रथमा बहुवचनं, पिण्डविच्छेददर्शिनः, पिण्डविच्छेददर्शिन् इति नकारान्त पुल्लिङ्गः प्रथमा बहुवचनमस्ति। पिण्डस्य विच्छेदः, पिण्डविच्छेदः, पिण्डविच्छेदं द्रष्टुं शीलमेषाम् इति पिण्डविच्छेददर्शिनः उपपदसमासः कृदन्तशब्दः। न इति अव्ययं, प्रकामभुजः, प्रकामं भुङ्क्ते इति प्रकामभुजः, प्रकामम् इति यथेच्छं, यथेच्छं भुञ्जते इति प्रकामभुजः उपपदसमासः कृद्वृत्तिः। श्राद्धे, श्राद्ध इति श्रद्धया दीयते इति श्राद्धम्, अतः श्राद्ध इति आकारान्त नपुंसकः सप्तम एकवचनं। स्वधा संग्रह तत्पराः, तस्मिन् पराः तत्पराः, स्वधायाः संग्रहः स्वधा संग्रहः, स्वधा संग्रहे तत्पराः स्वधा संग्रह तत्पराः इति सप्तमी तत्पुरुष समासः अकारान्त पुल्लिङ्गः प्रथमा बहुवचनमस्ति। मत्तः परं पिण्डविच्छेददर्शिनः वंश्याः स्वधा संग्रह तत्पराः श्राद्धे प्रकामभुजः नूनं न भवन्ति इति। मत्तः, मम मत्सकाशात्, मम इति मत् इति पञ्चमी, मत् अनन्तरं, मम मरणानन्तरं पिण्डविच्छेददर्शिनः पिण्डप्राप्तेः अभावं पश्यन्तः, नाम अग्रे पिण्डदानं कर्तुं कोऽपि नास्ति इति विच्छेदं, पिण्डदानस्य अभावं पश्यन्तः वंश्याः मम कुलीनाः पूर्वजाः स्वधा संग्रह तत्पराः, नाम पितृभोज्यस्य, नाम पितृभ्यः स्वधा इति
यदर्प्यते जलं वा भवतु अथवा पिण्डं वा भवतु यदर्प्यते तस्य भोज्यस्य संग्रहे तत्पराः संलग्नाः श्राद्धे पितृकार्ये प्रकामभुजः नाम यथेष्टं भोजनशालिनः नूनं निश्चयेन न भवन्ति न सन्ति नाम यथेष्टं भोजनं कुर्वन्तः न भवन्ति इति आशयः। मत् मम अनन्तरं मम मरणानन्तरं सन्तानाभावात् पिण्डं दातुं कोऽपि न भविष्यति इति अग्रे पिण्डविच्छेदं नाम निरन्तरतया श्राद्धकर्म कर्तुं कोऽपि नास्ति इति कृत्वा इति अभावं पश्यन्तः मम पूर्वजाः इदानीं स्वधासङ्ग्रहणे तत्पराः नाम यद् पिण्डं दत्तमस्ति तस्य संग्रहणे एव तत्पराः सन्ति न तु इदानीं भोजने श्राद्धे कर्मणि भोजने तत्पराः न सन्ति। एकवारं वर्षे एकवारं श्राद्धं क्रियते तर्हि तस्मिन् कर्मणि तस्मिन् दिने ते यथेच्छं दत्तं पिण्डं भुञ्जीरन् परन्तु अग्रे कोऽपि पिण्डं दातुं नास्ति यदि इदानीं यथेच्छं भोजनं कुर्मः सर्वं समापयामश्चेत् पुनः दिलीपस्य मरणानन्तरं पुनः बुभुक्षितैरेव भाव्यं भवेत् अतः ते पूर्वजाः स्वधासङ्ग्रहणतत्पराः इदानीं सन्ति यतोहि अग्रे पिण्डं दातुं कोऽपि न भविष्यति इति न केवलं मम दुःखं मम पीडा मम कर्तव्यम् अपि तु पितॄणां कर्तव्यमपि अग्रे न भवेदिति भयमस्ति अथवा पीडा वर्तते इति सन्तानाभावे यः पुत्रशोकः इत्युक्ते पुत्रप्राप्तेः अभावेन पुत्राप्राप्तेः कारणेन शोकः पुत्रस्य मरणेन शोकः न पुत्रस्य अभावेन शोकः अतः तां पीडाम् अनेन प्रकारेण सः बहिः प्रकाशयति। अतः पूर्वं तु उत्तराधिकारिणः अभावेन पृथिवी अपि मां न प्रीणाति एवमेव पितृऋणात् अमुक्तस्य मम पितरः अपि प्रीतिं न कुर्वन्ति यतोहि तेपि श्राद्धे कर्मणि यथेच्छं भोजनं कुर्वाणाः न वर्तन्ते इति पितृऋणात् अविमुक्तस्य दिलीपस्य पीडाम् अत्र वर्णितवान्। एवमेव पितॄणाम् अन्या पीडा भवति एकं तु पिण्डदानम् अपरं तु जलग्रहणं यतोहि तर्पणं क्रियते स्वधा नमस्तर्पयामि इत्यादि जलपानमपि क्रियते कार्यते एकं तु पिण्डदानेन भोजनं दीयते एवं तर्पणेन जलं दीयते अतः पितरः तावदेव खादन्ति तर्हि तत्रापि इदानीं बाधा वर्तते यतोहि तदपि कर्तुं नास्ति अग्रे सन्तानं नास्ति अतः मत्परं दुर्लभं मत्वा नूनम् आवर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णमुपभुज्यते इति मत् परम् अथवा अत्र समासः अपि वर्तुं शक्यते पृथगपि लेखितुं शक्यते पञ्चमी स्वीक्रियते पृथगपि समासः स्वीक्रियते एकम् अत्र एकमेव दर्शितं समस्तेन अतः मत् परं मत्परम् इति पञ्चमीपुरुषसमासः दुर्लभम् अकारान्त नपुंसकः द्वितीय एकवचनं मत्वा त्वान्तम् अव्ययं नूनम् इति अव्ययम् आवर्जितम् इति द्वितीय एकवचनं मया इति जानन्ति पयः इति पयस् सकारान्त नपुंसकं पयः अत्र सर्वत्रापि एकवचनमेव अस्ति यतोहि उपभुज्यते इति कर्मणि प्रयोगः अतः पूर्वैः अकारान्त पुल्लिङ्गः तृतीया बहुवचनं स्वनिश्वासैः अकारान्त पुल्लिङ्गः तृतीया बहुवचनम् अस्ति कवोष्णम् अकारान्त नपुंसकः प्रथम एकवचनम् उपभुज्यते उप इति उपसर्गः
भुज अभ्यवहार पालनयोः इति धातुः कर्मणि वर्तते लटि प्रथमपुरुष एकवचने। मत्परं दुर्लभं मत्वा मया आवर्जितं पयः पूर्वैः स्वनिश्वासैः नूनं कवोष्णम् उपभुज्यते। पूर्वैः पूर्वजैः इत्यर्थः। मत्परं मम मरणानन्तरं दुर्लभं मत्वा दुष्प्रापं दुःखेन प्राप्तुं योग्यं मत्वा ज्ञात्वा मया दिलीपेन आवर्जितं नाम दत्तं पयः जलं पूर्वैः पूर्वजैः कथम् उपभुज्यते कथं पयः पीयते इत्युक्ते स्वनिश्वासैः आत्मनः श्वासोच्छ्वासैः नूनं निश्चयेन कवोष्णं किञ्चिदुष्णम् उपभुज्यते। नाम किञ्चित् यथा एवं किञ्चित् आघ्राणेन भुक्तमिव मया भुक्तम् इति किञ्चित् श्वासेन तस्य आघ्राणं स्वीकुर्मः तर्हि जातम् इतिवत् किञ्चिदेव जलं पिबन्तः सन्ति इत्यर्थः। यतोहि मम मरणानन्तरं जलं दातुमपि अत्र कोऽपि नास्ति न भविष्यति, अतः इदानीमेव मया दत्तं जलं किञ्चित् श्वासेनैव उष्णीकुर्वन्तः तावदेव स्वीकुर्वन्ति। कवोष्णम् उपभुज्यते इत्युक्ते किञ्चिदेव तत्र स्वीकुर्वन्ति जलम् इत्यर्थः। यथा पूर्वं पिण्डस्वीकरणविषये उक्तं तथैव जलं दृष्ट्वा इदानीम् अस्माकं पुरतः भोज्यपदार्थाः भवन्ति परन्तु स्वीकर्तुं न शक्यते। तर्हि तादृशसन्दर्भे किं वदामः वयं, मया स्वीकृतं भोः, यतोहि आघ्राणं स्वीकृतं तर्हि खादितम् इति। तद्वत् तेषां स्थितिरस्ति। यतोहि अग्रे जलं दातुमपि कोऽपि नास्ति तात्पर्यम् अत्र वर्णितवान्। अतः पिण्डं दातुमपि कोऽपि नास्ति, जलं दातुमपि कोऽपि न भविष्यति इति मम पूर्वजाः दुःखिनः वर्तन्ते। इत्युक्ते इदानीमेव जलसंग्रहणे तत्पराः, इदानीमेव पिण्डसंग्रहणे नाम भोज्यसंग्रहणे तत्पराः सन्ति इति पितॄणामपि मम पितॄणात् अविमुक्तेन तैरपि पीडा अनुभूयते इति अस्मिन् श्लोके वर्णितवान्। न केवलं मम पीडा अपि तु पितॄणामपि पीडा अस्ति इति तात्पर्यं वर्णितवान्। इदानीं तत्र दिलीपस्य परिस्थितिं वर्णयति। दिलीपस्य स्थितिः कीदृशी वर्तते? एकं भागं पश्यामः, दिलीपः तेजस्वी वर्तते, प्रकाशः वर्तते। अपरस्मिन् भागे पश्यामः, दिलीपः अन्धकारे वर्तते इति दिलीपः लोकालोकपर्वतवत् वर्तते इति वर्णयति। सोऽहमिज्या विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च लोकालोकैवाचलः। सः अहम् इज्या विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशः च अप्रकाशः च लोकालोकः इव अचलः। सः अहं पूर्वोक्तः अहं, सः अहम् इति जानन्ति। अहम् इति अस्मशब्दस्य एकवचनम्। इज्या विशुद्धात्मा, इज्यया विशुद्धः आत्मा यस्य सः। इज्यया, इज्या इत्युक्ते यज्ञयागादिः इष्ट्यादिः। यज्ञयागादिकरणेन विशुद्धचरित्रः पवित्रचरित्रः पवित्र आत्मा वर्तते दिलीपः। तदा अत्र बहुव्रीहिसमासः। आत्मन् इति नकारान्तपुल्लिङ्गः प्रथमैकवचनं। प्रजालोपनिमीलितः, प्रजायाः लोपः। प्रजा इत्युक्ते अत्र सन्ततेः, लोपः इत्युक्ते अभावः, अदर्शनं। सन्ततेः अभावः। प्रजालोपेन निमीलितः, निमीलितः इत्युक्ते अन्धकारे विद्यमानः इति अर्थं वदामः अग्रे। प्रजालोपनिमीलितः इति तृतीयापुरुषसमासः। अकारान्तपुल्लिङ्गः। प्रकाशः अकारान्तपुल्लिङ्गः। च इति अव्ययम्। अप्रकाशः, न प्रकाशः अप्रकाशः अन्धकारः इत्यर्थः। नै तत्पुरुषसमासः। अकारान्तपुल्लिङ्गः। च इति अव्ययम्। लोकालोकः अकारान्तपुल्लिङ्गः। लोकश्चासौ अलोकश्च। लोकः अपि अयम् अलोकः इति तत्र कर्मधारे समासः।
इव इति अव्ययम् अचलः इति न चलति अचलः पर्वतः अकारान्त पुल्लिङ्गः अद्रिगोत्रगिरिग्रावाचैलशैलशिलोच्चयाः इति अमरः एवं रूपेण शब्दपरिचयः समासश्च इदानीम् अन्वयः एवमस्ति इज्यविशुद्धात्मा प्रजालोपनिमीलितः सः अहं लोकालोकः अचलः इव प्रकाशः च अप्रकाशः च अस्मि इज्याविशुद्धात्मा यज्ञयागादिकरणेन पवित्रान्तःकरणः पवित्रात्मा वर्ते यज्ञयागादिकरणेन मम आत्मा शुद्धः मम चरित्रं शुद्धं सर्वं शुद्धमस्ति परन्तु प्रजालोपनिमीलितः सन्ततेः अभावेन नेत्राभ्यां निमीलितः इत्युक्ते अन्धकारमिव पश्यन् अस्मि अन्धकारेण आवृतः अस्मि तादृशः अहं प्रजालोपनिमीलितः नाम सन्ततेः अभावेन निमीलितः नेत्ररहितः इव नाम अन्धकारयुक्तः सः अहं तादृशः पूर्वोक्तः नाम पुत्ररहितः सन्तानरहितः अहं दिलीपः लोकालोकः अचलः इव लोकालोकनामकपर्वतः इव प्रकाशः नाम दृश्यः अप्रकाशः अदृश्यश्च अस्मि इति लोकालोक इति पर्वतः यथा एकस्मिन् पार्श्वे एकस्मिन् समये प्रकाशमानः भवति अपरस्मिन् पार्श्वे अपरस्मिन् भागे तो अपरस्मिन् समये अप्रकाशः भवति तद्वत् अहमपि नाम यज्ञयागादिकरणेन अहं प्रकाशमानः नाम मम आत्मा शुद्धः वर्तते आत्मा पवित्रः वर्तते परन्तु सन्ततेः अभावेन अहम् अन्धकारयुक्तः अस्मि अथवा अप्रकाशः अस्मि यथा लोकालोकपर्वतः तस्य नामैव तथा अस्ति लोकः अलोकः लोकः इत्युक्ते प्रकाशः अलोकः इत्युक्ते अप्रकाशः एक एव पर्वतः एकस्मिन् पार्श्वे प्रकाशमानः भवति अपरस्मिन् पार्श्वे अप्रकाशमानः भवति नाम एकस्मिन् पार्श्वे तस्मिन् पर्वते अन्धकारः भवति अपरस्मिन् पार्श्वे तस्मिन्नेव पर्वते प्रकाशः अपि भवति तद्वत् एकस्मिन्नेव दिलीपे प्रकाशः अपि अस्ति अन्धकारः अपि अस्ति प्रकाशः कथं यज्ञयागादिकरणेन सः बलवान् वर्तते तेजस्वी वर्तते विशुद्धात्मा वर्तते प्रकाशमानः वर्तते अपरस्मिन् पक्षे विचारयामः तस्मिन्नेव शरीरे अथवा तस्मिन्नेव दिलीपे सन्ततेः अभावेन सः तस्मिन् न्यूनः वर्तते नाम अन्धकारेण युक्तः वर्तते अप्रकाशमानः वर्तते इति एकस्मिन्नेव दिलीपे प्रकाशमानत्वम् अप्रकाशमानत्वं च वर्तते नाम प्रकाशः अपि अस्ति अन्धकारः अपि अस्ति यथा लोकालोकपर्वते एकस्मिन्नेव पर्वते अन्धकारः अपि अस्ति प्रकाशः अपि अस्ति तद्वत् मम स्थितिरस्ति इति सः दिलीपः वसिष्ठम् उक्तवान् अग्रे सन्ततिः सर्वलोकसुखाय भवति इति वर्णयति नाम्नः नरकात् त्रायते इति पुत्रः इति उच्यते अतः सन्ततिः इति तत्र सर्वलोकोपकाराय इति वर्णयति यतोहि पितॄणात् मुक्तः भवति पुनः उत्तराधिकारी भवति एवं रूपेण सर्वविधमाशयं मनसि निधाय वर्णयति लोकान्तरसुखं पुण्यं तपोदानसमुद्भवम् सन्ततिशुद्धवंश्या हि परत्रेह च शर्मणे लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिः शुद्धवंश्या हि परत्र इह च शर्मणे लोकान्तरसुखम् अन्यः लोकः लोकान्तरं लोकान्तरस्य सुखं लोकान्तरसुखम् इति अकारान्त नपुंसकः प्रथमैकवचनं पुण्यम् इत्यपि अकारान्त नपुंसकं प्रथमैकवचनं तपोदानसमुद्भवं तपश्च दानञ्च
तपोदाने समुद्भवः यस्य तत् तपोदानसमुद्भवमिति अकारान्त नपुंसकं प्रथमैकवचनं बहुव्रीहि समासश्च। शुद्धवंश्या शुद्धश्चासौ वंशः शुद्धवंशः शुद्धवंशे भवा शुद्धवंश्या इति तद्धितान्तशब्दः। सन्ततिः इति इकारान्तस्त्रीलिङ्गः। हि इति अव्ययं, परत्र इत्यपि अव्ययं, इह इति अव्ययं, च इति अव्ययं, शर्मणे शर्मन् इति नकारान्त नपुंसकः, शर्म शर्मणि शर्माणि, शर्म शातसुखानि च इति अमरः। शर्म इत्युक्ते सुखमित्यर्थः, शर्मा इति न, तत्र शर्म इति, शर्म शातसुखानि च इति सुखमित्यर्थे वर्तते। अन्वयः एवमस्ति, तपोदानसमुद्भवं पुण्यं लोकान्तरसुखं भवति। हि शुद्धवंश्या सन्ततिः इह च परत्र शर्मणे भवति। तपोदानसमुद्भवं तपस्यया दानेन च उत्पन्नं पुण्यं सुकृतं लोकान्तरसुखं भवति। नाम परलोके आनंददायकं भवति, परलोके सुखकरं भवति। परन्तु हि शुद्धवंश्या शुद्धकुले पवित्रकुले उत्पन्ना सन्ततिः संतानम् अपत्यम् इह च नाम अस्मिन् लोके तथा च परत्र परलोके च शर्मणे नाम सुखाय कल्याणाय भवति। नाम अस्मिन् लोकेपि प्रत्यक्षतया उपकारेण अस्मिन् लोके सुखाय भवति, परोक्षतया उपकारेण इत्युक्ते पितृऋणात् मुक्तो भवति। नाम पितरौ पितृऋणात् मुक्तौ भवतः येन तत्र पूर्वजानामपि उपकाराय भवति। अतः पूर्वजानां कृतेपि पितॄणां कृतेपि सुखाय भवति, अत्र विद्यमानयोः पित्रोः कृतेपि सुखाय भवति। अतः इहलोके परलोके च शुद्धवंश्या सन्ततिः पवित्रकुले उत्पन्ना सन्ततिः उपकाराय भवति, सुखाय भवति। परन्तु तपोदानसमुद्भवं यत् पुण्यमस्ति तत् केवलं लोकान्तरसुखं भवति, नाम स्वर्गसुखमेव भवेत्। परन्तु इह सुखार्थं शुद्धवंश्या सन्ततिः आवश्यकी। तपस्यायाः आचरणेन एवं दानकरणेन च अलौकिकं पुण्यमिति वदामः खलु। अलौकिकप्राप्तिः कदाचित् इदानीमेव प्राप्यते इति वक्तुं न शक्यते, तपस्याः आचरणेन इदानीमेव फलं प्राप्यते इति वक्तुं न शक्नुमः। एवं दानकरणेन इदानीमेव पुण्यं भवति, इदानीमेव फलं प्राप्यते इति वक्तुं न शक्नुमः। अतः तत् लोकान्तरसुखं नाम अलौकिकं सुखं तत्। परन्तु सन्ततिः या वर्तते, सन्ततिः लौकिकसुखमपि अस्ति अलौकिकसुखमपि अस्ति। अतः इह परत्र च अस्मिन् लोके लोकान्तरे अपि एतद् सुखाय भवति इति सन्ततेः तत्र सर्वलोकोपकारकत्वम् अथवा सर्वलोकसुखत्वं वर्णितवान् अस्ति। इदानीम् एतावत्पर्यन्तं दिलीपे सन्ततेः अभावं दृष्ट्वा वसिष्ठस्य दुःखं नास्ति वा, परितापः नास्ति वा इति इदानीं वर्णयति। तया हीनं विधातर्मां कथं पश्यन्न दूयसे, सिक्तं स्वयमिव स्नेहात् वन्ध्यमाश्रमवृक्षकम्। तया हीनं विधातः मां कथं पश्यन् न दूयसे, सिक्तं स्वयं इव स्नेहात् वन्ध्यम् आश्रमवृक्षकम्। तया जानन्ति हीनं, हीन आकारान्त पुल्लिङ्गः द्वितीयकवचनं, विधातः स्रष्टा प्रजापतिर्विधा, स्रष्टा प्रजापतिर्विधाता, विधाता विश्वसृड्विधिः, विधातः ब्रह्मस्वरूपः वसिष्ठः, हे विधातः इति प्रथमैकवचनं सम्बोधने। माम् इति द्वितीयैकवचनं, कथम् इति अव्ययं, पश्यन् इति पश्यत् तकारान्त पुल्लिङ्गः प्रथमैकवचनं, पश्यन् पश्यन्तौ पश्यन्तः, न इति अव्ययं, दूयसे दूम् उपतापे धातुः, दूयते दूयेते दूयन्ते दूयसे इति लटि
मध्यमपुरुषे एकवचने सिक्तम् अकारान्त पुल्लिङ्गः द्वितीयैकवचनं स्वयमिति अव्ययम् इव इत्यपि अव्ययम् स्नेहात् स्नेह इति अकारान्त पुल्लिङ्गः पञ्चमेकवचनं वन्ध्यम् अकारान्त पुल्लिङ्गः प्रथमे द्वितीयैकवचनम् आश्रमवृक्षकम् अकारान्त पुल्लिङ्गः द्वितीयैकवचनम् आश्रमवृक्षकम् ह्रस्वः वृक्षः वृक्षकः आश्रमस्य वृक्षकः आश्रमवृक्षकः इति षष्ठी तत्पुरुषसमासः अन्वयः एवमस्ति हे विधातः तया हीनं मां स्नेहात् सिक्तं वन्ध्यम् आश्रमवृक्षकम् इव पश्यन् कथं न दूयसे। हे विधातः हे ब्रह्मन् वसिष्ठ तया इत्युक्ते सन्तत्या हीनं रहितं नाम सन्ततिरहितं मां दिलीपं स्नेहात् प्रेम्णा स्वयं आत्मना सिक्तं सेचनेन सेकेन वर्धितं वन्ध्यं निष्फलम् आश्रमवृक्षकं मुनेः आवासस्य तरुपोतं नाम ह्रस्ववृक्षं सस्यम् इव यथा तथा पश्यन् अवलोकयन् कथं केन प्रकारेण न दूयसे न हि परितपसि परितापः किमर्थं न भवति इति। हे ब्रह्मन् वसिष्ठ सन्तत्या हीनं मां स्नेहात् प्रेमकारणेन स्वयं सिक्तं वन्ध्यम् आश्रमवृक्षकमिव नाम स्वेन पालितं पोषितं वन्ध्यं वृक्षकमिव वन्ध्यम् आश्रम यदि आश्रमे कश्चित् लघु वृक्षः अथवा लघु सस्यं भवता सिक्तं भवता पालितं नाम तस्य सस्यस्य कृते भवता निरन्तरं जलं स्थापितं निरन्तरं संरक्षणं कृतं पालनं कृतं पोषणं कृतं तथापि फलमेव नागतं तत् सस्यं फलमेव यदि न यच्छति न ददाति तर्हि भवतः दुःखं न भवति वा। एवमेव एतावत्पर्यन्तं मम सन्ततेः अभावं दृष्ट्वापि प्रेमकारणेन तदा स्नेहादिति वदति प्रेमकारणेन यथा आश्रमवृक्षकस्य विषये भवतः परितापः अवश्यं भवति तथैव मम विषये न भवति वा इति सः पृष्टवान्। नाम एतावत्पर्यन्तं सन्ततेः अभावकारणेन भवतः अपि परितापः नास्ति वा दुःखं नास्ति वा यदि आश्रमे भवता एव पोषितः पालितः सिक्तः वृक्षः यदि फलं न ददाति चेत् भवते यथा दुःखं भवति तथैव सन्ततिहीनं मां दृष्ट्वा भवतः परितापः न भवति वा दुःखं न भवति वा इति तत्र दिलीपः वसिष्ठं दुःखेन पृच्छति। इदानीं सन्ततेः अभावे स्वकीयपीडाम् एवं रूपेण प्रतिपादयति गजस्य पीडा यथा भवति तथा मम पीडा वर्तते इति सन्ततेः अभावे स्वकीयपीडाम् एवं रूपेण तत्र प्रतिपादयति प्रकाशयति। असह्यपीडं भगवन् ऋणमन्त्यमवेहि मे अरुन्तुदमिवालानमनिर्वाणस्य दन्तिनः। असह्यपीडं भगवन् ऋणम् अन्त्यम् अवेहि मे अरुन्तुदम् इव आलानम् अनिर्वाणस्य दन्तिनः। असह्यपीडं न सह्यम् असह्यम् असह्यम् असह्या पीडा यस्मिन् तत् असह्यपीडं यस्मिन् कर्मणि पीडा असह्या तादृशं कर्म तादृश स्थितिः इत्यर्थः। अतः बहुरी समासः अकारान्त नपुंसकः प्रथमैकवचनमस्ति। भगवन् भगवत् तकारान्त पुल्लिङ्गः सम्बोधने एकवचनं ऋणम् इति अकारान्त नपुंसकः द्वितीयैकवचनं
अन्त्यम अकारान्त नपुंसकः द्वितीयकवचनम् अवेहि अव आ इहि अव अव इहि अवेहि अवेहि जानीहि अवगच्छ इत्यर्थः अव इहि अवेहि अवगच्छ इत्यर्थः इण्गतौ इति धातुः लोट् लकारे मध्यमपुरुषे एकवचने एहि इतात् इदम् इत इहि इतात् इदम् इत इति मे मम मे इति षष्ठे एकवचनम् अरुन्तुदम् अकारान्त पुल्लिङ्गः अरुन्तुदति इति अरुन्तुदः उपपदसमासः कृद्वृत्तिः अकारान्त पुल्लिङ्गः द्वितीय एकवचनम् इव इति अव्ययम् आलानम् आलानम् इति अकारान्त नपुंसकः प्रथमैकवचनं तत्रापि ऋणम् अन्त्यमित्यपि प्रथमैकवचनमेव मया द्वितीयैकवचनम् इति उक्तं प्रथमैकवचनमेव तत्र आलानमित्यपि प्रथमैकवचनम् आलानं बन्धनस्तम्भे इति अमरः आलानम् इत्युक्ते बन्धनस्तम्भः अनिर्वाणस्य न विद्यते निर्वाणः यस्य सः न विद्यते निर्वाणं यस्य सः अनिर्वाणः तस्य इति षष्ठी अत्र बहुव्रीहि समासः निर्वाणम् इत्युक्ते गजमज्जनम् इत्यर्थः निर्वाणम् इत्युक्ते गजमज्जनम् गजमज्जनरहितस्य अनिर्वाणस्य गजमज्जनरहितस्य इत्यर्थः बहुव्रीहि समासः दन्तिनः दन्ताः प्रशस्ताः दन्ताः सन्ति येषाम् इति अस्य इति दन्ती तस्य दन्तिनः नाम गजस्य इत्यर्थः अतः दन्तिन् इति नकारान्त पुल्लिङ्गः षष्ठे एकवचनमस्ति एवञ्च अन्वयः हे भगवन् मे अन्त्यं ऋणम् अनिर्वाणस्य दन्तिनः अरुन्तुदम् आलानमिव असह्यपीडम् अवेहि इति हे भगवन् हे पूजनीय वसिष्ठ मम दिलीपस्य अन्त्यं ऋणम् अन्तिमं ऋणम् अन्येभ्यः ऋणात् अहं मुक्तः अस्मि अन्यद् ऋणं नास्ति ऋषिऋणं वा देवऋणं वा अन्यत् किमपि ऋणं नास्ति सर्वम् आचरितमस्ति परन्तु पितृऋणमिति एकं ऋणम् अवशिष्टमस्ति अतः अन्त्यम् अन्तिमं ऋणं पैतृकं ऋणम् अनिर्वाणस्य तादृशम् अन्तिमं ऋणं मां कथं पीडयति इति चेत् अनिर्वाणस्य दन्तिनः अरुन्तुदम् आलानमिव अनिर्वाणस्य इत्युक्ते मज्जनरहितस्य यतोहि गजः स्नानकरणेन अत्यन्तं फ्री भवति इत्युक्ते शिथिलशरीरः भवति सौख्यम् अनुभवति परन्तु इदानीं मज्जनरहितस्य गजमज्जन स्नानरहितस्य दन्तिनः गजस्य अरुन्तुदम् इत्युक्ते मर्मस्थानपीडकम् अत्यन्तपीडकम् आलानम् इव गजबन्धनस्य स्तम्भम् इव बन्धनस्तम्भम् इव यथा तथा असह्यपीडम् असहनीयया पीडया युक्तम् अवेहि जानीहि नाम दिलीपः स्वकीयपीडाम् एवं प्रतिपादयति सन्तानस्य अभावेन हे भगवन् हे वसिष्ठ यथा मज्जनरहितः गजः मर्मस्थानपीडकं गजबन्धनस्य स्तम्भम् असहनीयपीडया युक्तं तो असहनीयपीडया युक्तः वर्तते भासते तथैव मां जानीहि इति अत्र नाम पीडा एवमस्ति असहनीया वर्तते कथम् असहनीया वर्तते सा पीडा इति चेत् गजस्य यथा स्थितिः गजः आलाने बद्धः वर्तते नाम आलानम् इत्युक्ते गजबन्धनस्तम्भः सामान्यस्तम्भे गजं न बध्नन्ति विशिष्टः स्तम्भः भवति यथा सः उत्पाट्य नेतुं न शक्नुयात् तथा दृढं बलं
बलयुतं अथवा बलयुतः स्तम्भः भवति। तादृश स्तम्भे बद्धः वर्तते गजः। बहुकालात् यदि बद्धः भवति गजः तर्हि स्नानं तु न भवति, तर्हि मज्जनरहितः भवति सः गजः। तेन सः अत्यन्तं पीडाम् अनुभवति। अतः हृदयविद्रावकम् इति वदामः खलु, तद्वत् मर्मस्थान पीडा भवति, मर्मपीडा भवति। तादृश पीडायां विद्यमानस्य गजस्य स्थितिः यथा वर्तते तादृशी एव पीडा मम अन्तिम ऋणस्य अविमोचनेन भवति। अतः अन्तिमं ऋणं, पैतृकं ऋणम् इति यद्वर्तते तद् गजस्य मज्जनरहितस्य पीडादायकम् आलानं यथा भवति, नाम गजस्य कृते पीडादायकं किमस्ति इदानीं बन्धनम्। आलाने नाम गजबन्धनस्तम्भः यः वर्तते तादृशस्तम्भः एव इदानीं गजस्य कृते पीडादायकः। यतोहि बन्धनं नास्ति चेत् गजः सुखेन स्नानादिकं करोति, सः आनन्देन तिष्ठति। अतः आलानं यथा भवति गजस्य कृते तथा मम कृते सन्तानाभावः, नाम पैतृकं ऋणम् इति। पैतृकं ऋणम् इति एकं ऋणम् अवशिष्टमस्ति। तद् ऋणं कदा विमुक्तं भवति, यदा सन्तानं भवति। अतः पैतृकं ऋणम् इति गजस्य आलानमिव वर्तते मम कृते। गजस्य कृते यथा आलानं बन्धनस्तम्भः अत्यन्तं पीडादायकः, असहनीयपीडादायकः भवति, तथैव पैतृकं ऋणम् इति यद्वर्तते तदपि मम कृते अत्यन्तं पीडादायकं वर्तते। अतः असह्यपीडं नाम असहनीयपीडया युक्तं मां जानीहि, नाम अत्यन्तं पीडायुक्तः अहम् इति भवान् अवगच्छतु। यतोहि अन्तिमं ऋणं विमुक्तं नास्ति। अतः गजस्य पीडा यथा तथैव मम पीडा वर्तते इति आशयम् अस्मिन् श्लोके प्रतिपादितवान्। इदानीं पुत्रप्राप्तिद्वारा पितॄणात् मुक्तिर्भवति इति अत्र वर्णयति। तस्मान्मुच्येत यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेऽर्थे तदधीना हि सिद्धयः। तस्माद् मुच्ये यथा तात संविधातुं तथा अर्हसि इक्ष्वाकूणां दुरापे अर्थे तदधीना हि सिद्धयः। तस्मात् इति पंचमे एकवचनं। मुच्यते कर्मणि लटि उत्तमपुरुष एकवचनं। यथा इति अव्ययं, तात इति पूजनीय इत्यर्थे, पूज्यार्थे संबोधने एकवचनमस्ति। संविधातुम् इति तुमुनन्तम् अव्ययं, तथा इति अव्ययम्। अर्हसि अर्ह पूजायाम् इति लटि मध्यमपुरुष एकवचने। इक्ष्वाकूणाम् इति इक्ष्वाकु इति उकारान्तपुल्लिङ्गः षष्ठी बहुवचनं। दुरापे दुराप इति अकारान्तपुल्लिङ्गः सप्तमे एकवचनम्। अर्थ इत्यपि अकारान्तपुल्लिङ्गः सप्तमे एकवचनं। तदधीना तव अधीनाः इत्यर्थः। तदधीनाः इति षष्ठी तत्पुरुषसमासः। दुःखेन आप्यते इति दुरापः उपपदसमासः कृद्वृत्तिः। अन्वयः एवमस्ति। तात हे तात तस्मात् यथा मुच्ये तथा संविधातुम् अर्हसि हि इक्ष्वाकूणां दुरापे अर्थे सिद्धयः त्वदधीनाः। हे तात, हे पूजनीय वसिष्ठ, तस्मात् नाम पितृऋणात् यथा मुच्ये येन प्रकारेण मुक्तः भविष्यामि, मुक्तः भवामि, तथा संविधातुम् अर्हसि, तेन प्रकारेण त्वं कर्तुम् अर्हसि, नाम विधिविधानादिकम् अथवा उपायादिकं कर्तुम् अर्हसि। यतः हि यतः इक्ष्वाकूणाम् इक्ष्वाकुकुले उत्पन्नानां राज्ञां दुरापे अर्थे दुःखेन प्राप्तुं योग्ये प्रयोजने
नाम यदा कदापि इक्ष्वाकुकुले कष्टम् आगतं, कापि आपत्तिरागता, तदा सिद्धयः त्वदधीना, सिद्धयः इत्युक्ते कार्यसाफल्यानि, तत् सफलीकरणमिति त्वदधीनाः, त्वदधीनं भवतः अधीने एव वर्तते। अतः पितॄणात् अहं यथा मुक्तो भवामि तथा भवान् करोतु, भवान् कर्तुं योग्यः वर्तते। यतोहि इतः पूर्वमपि इक्ष्वाकुकुले राज्ञां यानि यानि कष्टानि आगतानि तानि सर्वाण्यपि कष्टानि भवता दूरीकृतानि। अतः भवतः अधीनेव, भवतः मार्गदर्शनेव, भवतः सविधेव मम समस्यायाः समाधानं वर्तते इति आशयं प्रकटीकुर्वन् दिलीपः वसिष्ठे विद्यमानं विश्वासमपि वर्णयति परोक्षतया। अतः यथा अहं मुक्तो भवामि तथा भवान् समाधानं वक्तुम् अर्हति, यतोहि इक्ष्वाकुकुले इतः पूर्वं यत्किमपि कष्टम् आगतं, दुःखेन तत् कष्टं दूरीकर्तुं योग्यं चेदपि भवता तत् सर्वं प्रयोजनं साधितमस्ति अथवा कष्टं दूरीकृतमस्ति। अतः सर्वविधसाफल्यं भवदधीनमेव अस्ति। अतः मम कष्टस्यापि समाधानम् अथवा साफल्यं भवदधीनमेव अस्ति इति स्वकीयं दुःखं, स्वकीयां पीडाम् एतैः श्लोकैः सः दिलीपः वसिष्ठम् उक्तवान्। तर्हि इदानीम् एवं रूपेण सः दिलीपः स्वकीयं कष्टं वसिष्ठस्य सविधे उक्तवान्। अतः दिलीपः इदानीं विचारं करोति, किमर्थम् एवं, नाम एतावत्पर्यन्तं सन्तानं किमर्थं न जातं, तत्र कारणं किम् इति इदानीं सः ध्यानेन अवलोकितवान् इति वर्णयति। इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रमृषिस्तस्थौ सुप्तमीन इव ह्रदः। इति विज्ञापितः राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिः तस्थौ सुप्तमीनः इव ह्रदः। इति अव्ययं विज्ञापितः अकारान्त पुल्लिङ्गः प्रथमैकवचनं, राज्ञा राजन् शब्दः तृतीयैकवचनं, ध्यानस्तिमितलोचनः अकारान्त पुल्लिङ्गः प्रथमैकवचनं, ध्यानेन स्तिमिते लोचने यस्य सः इति बहुव्रीहि समासः, क्षणमात्रं क्षणः एव क्षणमात्रम् इति तत्पुरुष समासः तन्मात्रम् इतिवत्, ऋषिः इति इकारान्त पुल्लिङ्गः प्रथमैकवचनं, तस्थौ ष्ठागतिनिवृत्तौ धातुः लिटि तस्थौ तस्थतुः तस्थुः प्रथमैकवचनमस्ति, सुप्तमीनः सुप्तः मीनः यस्य सः, सुप्ताः मीनाः यस्य सः, सुप्ताः मीनाः यस्य सः सुप्तमीनः ह्रदः इत्यर्थः। अतः बहुव्रीहि समासः अकारान्त पुल्लिङ्गः, इव इति अव्ययं ह्रदः इति अकारान्त पुल्लिङ्गः प्रथमैकवचनम्। इति विज्ञापि इदानीं अन्वयः एवमस्ति, इति राज्ञा विज्ञापितः ऋषिः ध्यानस्तिमितलोचनः क्षणमात्रं सुप्तमीनः ह्रदः इव तस्थौ। इति एवं रूपेण राज्ञा विज्ञापितः, राज्ञा दिलीपेन विज्ञापितः नाम निवेदितः, प्रार्थितः ऋषिः वसिष्ठः ध्यानस्तिमितलोचनः ध्यानेन निश्चलनेत्रः नाम एवं रूपेण किञ्चित् क्षणं नाम ध्यानेन एकाग्रचित्तेन, निश्चलनेत्रः नाम चञ्चलरहितः, एकाग्रबुद्ध्या इत्यर्थः, एकाग्रतया क्षणमात्रं फलमात्रम् एकक्षणं सुप्तमीनः ह्रदः इव नाम ह्रदे मीनाः निद्रान्ति चेत्, मीनाः कियत्पर्यन्तं निद्रान्ति, एकक्षणं, ततः निद्रितमत्स्यः, सुप्तमीनः इत्युक्ते निद्रितमत्स्यः ह्रदः इत्युक्ते मत्स्याः मीनाः निद्रां कुर्वन्ति चेत् यथा ह्रदः तडागः
चञ्चलरहितः भवति एकक्षणं यावत्, तद्वत् तत्र मुनिरपि एकक्षणं सः तथा निश्चलः स्थितवान्। नाम निश्चलः ध्यानेन सः नेत्रे निमील्य एकक्षणं यावत् तटस्थः अभवत्, इत्युक्ते अचलः अभवत्, चञ्चलरहितः अभवत्। यथा मीनेषु सुप्तेषु ह्रदः तटस्थो भवति, एकक्षणं यदि मीनाः निद्रान्ति तर्हि तावदेकक्षणपर्यन्तं ह्रदः तटस्थो भवति, नाम ह्रदः चञ्चलरहितः भवति। तद्वत् एकक्षणं यावत् वसिष्ठः अपि ध्यानेन निश्चलनेत्रः अभवत्, येन सः तटस्थो जातः इति। तर्हि सः ध्यानेन किं दृष्टवान् इति चेत् अग्रे वर्णयति। सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्। सः ध्यानेन दिलीपस्य सन्ततेः अभावं दृष्टवान्। किमर्थम् एतावान् विलम्बः जातः, एतावत्पर्यन्तं दिलीपस्य सन्ततिः कुतो नास्ति इति तस्य मूलं कारणं सः वसिष्ठः ध्यानेन अवलोकितवान् इति वर्णयति। सः अपश्यत् प्रणिधानेन सन्ततेः स्तम्भकारणं भावितात्मा भुवः भर्तुः अथ एनं प्रत्यबोधयत्। सः जानन्ति अपश्यत् दृशिर् प्रेक्षणे धातुः लङ्लकारे प्रथमपुरुषे एकवचने अपश्यत् अपश्यताम् अपश्यन् इति। प्रणिधानेन अकारान्त नपुंसकः तृतीय एकवचनं, सन्ततेः सन्तति इति इकारान्त स्त्रीलिङ्गः षष्ठे एकवचनं। स्तम्भकारणं स्तम्भस्य कारणं स्तम्भकारणं नाम अवरोधकारणं। स्तम्भः इत्युक्ते तटस्थः भवति, तर्हि अवरोधः इत्यर्थः, अवरोधस्य कारणम् इत्यर्थः। षष्ठी तत्पुरुषसमासः। भावितात्मा स्तम्भकारणमिति अकारान्त नपुंसकः प्रथमैकवचनं। भावितात्मा भावितात्मन् नकारान्त पुल्लिङ्गः प्रथमैकवचनं। भावितः आत्मा यस्य सः इति बहुव्रीहि समासः पुल्लिङ्गे वर्तते। भुवः भूः भुवो भुवः इति स्त्रीलिङ्गे ऊकारान्त स्त्रीलिङ्गे षष्ठे एकवचनं। भर्तुः भर्तृ इति ऋकारान्त पुल्लिङ्गः षष्ठे एकवचनं। अथ इति अव्ययम्। एनम् एतद् शब्दः एतम् एनम् एतौ एनौ एतान् एनान् इति। अतः द्वितीय एकवचनमस्ति। प्रत्यबोधयत् प्रति उपसर्गः अस्ति, बुध अवगमने निचि अबोधयत् बोधयति इत्यस्य अबोधयत् लङ्लकारे प्रथमपुरुषे एकवचनम्। अबोधयत् अबोधयताम् अबोधयन् इति चलति। अन्वयः एवमस्ति। भावितात्मा सः प्रणिधानेन भुवः भर्तुः सन्ततेः स्तम्भकारणम् अपश्यत् अथ एनं प्रत्यबोधयत्। भावितात्मा इत्युक्ते भावितः इत्युक्ते पवित्रः इत्यर्थः। पवित्रहृदयः सः कः दिलीपः वसिष्ठः प्रणिधानेन इत्युक्ते ध्यानेन एकाग्रतया भुवः भर्तुः पृथिव्याः रक्षकस्य दिलीपस्य सन्ततेः सन्तानस्य स्तम्भकारणम् अवरोधस्य हेतुम् अपश्यत् दृष्टवान्। नाम एकक्षणं सः स्तिमितलोचनः अभवत्। तेन सः विदारकं विद्रावकम् उभयतापि। अतः सः वसिष्ठः एकाग्रतया पृथ्वीपालकस्य दिलीपस्य सन्ततेः अभावकारणं दृष्टवान्। दृष्ट्वा अनन्तरम् एनं नाम दिलीपं प्रत्यबोधयत्, बोधितवान् नाम उक्तवान्, दिलीपम् उक्तवान् इत्यर्थः। सः पवित्रहृदयः नाम
ध्यानेन पश्यन्तु एकं विशेषणं कथं भवति इति सा ध्यानेन अवलोकितवान् किम् अवलोकितवान् इति स एव जानाति वसिष्ठ एव यदि अन्यथा वदेत् तर्हि पवित्रहृदयः कथं भवति अतः पवित्रहृदयः नाम शुद्धान्तःकरणः सः वसिष्ठः इति कथनेन सः यदस्ति तदेव कथयति इति अनेन पदेन ज्ञायते नो चेत् एतस्य विशेषणस्य किं महत्त्वम् अतः पवित्रहृदयः नाम सः शिष्येषु वत्सलः नाम दिलीपे अत्यन्तं स्निह्यति इति कृत्वा स्नेहकारणात् इति पूर्वमपि उक्तवान् अतः योग्यमेव आप्तमेव वाक्यं कथयति इति अनेन ज्ञायते अतः पवित्रात्मा पवित्रहृदयः सः वसिष्ठः एकाग्रचित्तेन पृथ्वीपालकस्य दिलीपस्य सन्ततेः अवरोधकारणं किमर्थम् एतावान् विलम्बः जायते इति सः कारणं दृष्टवान् किं कारणं तत् इति चेत् अग्रिमश्लोके वर्णयति एतदुक्त्वा समापयामः इदानीं सन्ततेः अवरोधे कारणं किम् इति वर्णयति पुरा शक्रमुपस्थाय तवोर्वीं प्रतियास्यतः आसीत् कल्पतरुच्छायामाश्रिता सुरभिः पथि पुरा शक्रम् उपस्थाय तव उर्वीं प्रति यास्यतः आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिः पथि पुरा इति अव्ययम् शक्रम् अकारान्त पुल्लिङ्गः द्वितीयैकवचनं शक्रः इति इन्द्रः उपस्थाय इति लेबन्तमव्ययम् तव इति जानन्ति उर्वीम् इति ईकारान्त स्त्रीलिङ्गः द्वितीयैकवचनं प्रति इति अव्ययम् यास्यतः यास्यतः इति यास्यन् यास्यन्तो यास्यन्तः इति यास्यतः यास्यतोः यास्यताम् इति षष्ठैकवचनम् आसीत् इति जानन्ति कल्पतरुच्छायाम् आकारान्त स्त्रीलिङ्गः द्वितीयैकवचनं कल्पतरोः छाया कल्पतरुच्छाया षष्ठीपुरुषसमासः आश्रिता इति आकारान्त स्त्रीलिङ्गः प्रथमैकवचनं सुरभिः इति ईकारान्त स्त्रीलिङ्गः प्रथमैकवचनं पथि पथिन् इति नकारान्त पुल्लिङ्गशब्दः पन्थाः पन्थानो पन्थानः पथि इति सप्तमैकवचनम् अन्वयः एवमस्ति पुरा शक्रम् उपस्थाय उर्वीं प्रति यास्यतः तव पथि कल्पतरुच्छायाम् आश्रिता सुरभिः आसीत् इति इदानीं सन्ततेः अवरोधकारणं किं कुतः भवतः सन्ततेः विलम्बः जायते इति चेत् अत्र कारणम् आरब्धवान् पुरा पूर्वकाले एकस्मिन् समये शक्रम् इन्द्रम् उपस्थाय मिलित्वा अथवा सम्पूज्य उर्वीं पृथिवीं प्रति उद्दिश्य नव पृथिवी रिटर्न पृथिवीम् उद्दिश्य यास्यतः आगमिष्यतः गमिष्यतः इत्युक्ते पृथिवीं पुनः आगमिष्यतः तव भवतः दिलीपस्य पथि मार्गे कल्पतरुच्छायां कल्पवृक्षस्य अनातपम् अथवा अनातपे आश्रिता उपविष्टा सुरभिः कामधेनुः आसीत् अभूत् आनाकरथवर्त्मनामिति पूर्वमेव उक्तवान् अतः इक्ष्वाकुवंशे ये राजानः आसन् ते सर्वेपि स्वर्गपर्यन्तं गत्वा आगच्छन्ति स्म इति पूर्वमेव वर्णितमस्ति अतः दिलीपः अपि कदाचित् एकवारं स्वर्गं गतवान् तत्र इन्द्रं सम्पूज्य इन्द्रं मिलित्वा पृथ्वीम् आगच्छन् आसीत् तस्मिन् समये आकाशे तत्र मार्गे आकाशे इति नोच्यते इदानीं मार्गे कल्पतरुवृक्षस्य अधः सुरभिः उपविष्टा आसीत् एतावत्पर्यन्तमेव अत्रार्थं सुरभिः उपविष्टा आसीत् तस्य सन्तानस्य च तस्य सन्तानावरोधस्य च किं कः सम्बन्धः इति चेत् अग्रे पुनः वदिष्यते अतः तत्र सन्ततेः अवरोधे कारणम् आरब्धवान् अस्ति भवान् पूर्वं स्वर्गं गत्वा पृथ्वीम् आगच्छन् आसीत् तस्मिन् सन्दर्भे तत्र मार्गे एव नन्दिनी सुरभिः उपविष्टा आसीत् कल्पतरोः नाम कल्पवृक्षस्य अधः इति एतावत्पर्यन्तम् अग्रे किं कारणमिति पुनः अग्रिमकक्षायां पश्यामः कोऽपि प्रश्नः अस्ति आचार्य
एकः संशयः अस्ति, पाठबन्धः अस्ति। मातुः माता मातामही, पितुः पितामहः, तद्वत् गुरोः गुरुः इत्यस्य एकपदं किमपि अस्ति वा? गुरोः गुरुः, गुरोः गुरुः। गुरोः गुरुः इति वा? नास्ति। आम्। गुरोः गुरुः इति गुरुः एव वक्तुं शक्यते। गुरोः गुरुः गुरुः इत्येव। एकवारमपि वदिष्यति वा? न श्रुतं। तद् पदं किं वक्तुं शक्यते? गुरुः इत्येव। गुरोः गुरुः गुरुः इत्येव, अन्यः शब्दः नास्ति। नाम भिन्नार्थे एव। गुरोः गुरुः इति भिन्नः एव। अयं गुरुः भिन्नः, सः गुरुः भिन्नः। अतः गुरोः गुरुः इति गुरुः इति समासः एव। तथैव शक्यते। धन्यवादः। अतः एतावत्पर्यन्तं सः दिलीपः आदौ राज्ये सर्वं कुशलम् इति उक्तवान्। अनन्तरं तर्हि आगमनस्य किं प्रयोजनं, किं कारणम् इति वदन् एतावत्पर्यन्तं सुदक्षिणायां सन्ततिर्नास्ति, सन्ततेः अभावः, आवयोः सन्ततिर्नास्ति। तर्हि सन्ततिः नास्ति चेत् तत्र किं किं दुःखं भवति इति क्रमशः कैश्चित् श्लोकैः सः स्वकीयम् आशयं प्रकटितवान्। तत्र पितृऋणात् मुक्तः न भवेयम् इति इत्यादिकं दुःखं सः तत्र प्रकटीकृतवान्। अनन्तरं तर्हि दिलीपस्य प्रार्थनां श्रुत्वा सः एकक्षणं यावत् वसिष्ठः ध्यानेन अवलोकितवान्, किमर्थम् एवं विलम्बः जायते इति। तर्हि तत्र उत्तरमपि आरब्धवान्, नाम सन्ततेः अवरोधकारणमपि तत्र आरब्धवान्। एकः श्लोकः जातः। पुनः तत्र अवरोधस्य कारणानि अग्रे वर्णयति। एतावत् अद्य जातमस्ति। तर्हि अग्रिम कक्षायां मिलामः कदाचित् शनिवासरे एव। शनिवासरे वा शुक्रवासरेपि रिक्तता अस्ति वा? अस्ति महोदय। ओके, अस्माकं विरामः इदानीम् आरब्धः अस्ति। पुनः अपरापि योजना आरप्स्यते, महाभाष्यमिति प्रकल्पः। कर्णाटकसंस्कृतविश्वविद्यालयेन सः प्रकल्पः आरब्धः अस्ति। तत्र प्रातः मया पाठनीयं भविष्यति महाभाष्यम्। आरब्धं महोदय? न आरप्स्यते इदानीं प्रायशः सप्ताशीतिर्वा 70 जनाः इदानीम् आवेदितवन्तः। तत्र 170। तत्र वस्तुतः अस्माभिः चिन्तितं 20 वा 30 वा, तावन्तः एव पर्याप्ताः, परन्तु अधिकाः प्रविष्टाः सन्ति। तर्हि इदानीं तेषां चयनं, तत्र परीक्षणं, मौखिकपरीक्षणं भविष्यति। तद्वारा चयनं करिष्यते तैः आयोजकैः। ततः परीक्षा परश्वः आरभ्य अस्ति। पुनः महाभाष्यं पाठनीयमस्ति महोदय। मम अर्हता अस्ति वा तत्र? तत्र किमपि आवेदनीयमस्ति। आवेद्य नाम व्याकरणज्ञानं सामान्यम् अपेक्षितं, भाषायां सामर्थ्यं किञ्चित् आवश्यकं। नाम भाष्यस्य अवगमनं भवेत् खलु, अतः सामान्यं व्याकरणं, किञ्चित् वार्तालापे सामर्थ्यं, तावत्। भवतः योग्यता अस्ति। आवेदनं करोमि, परन्तु इतोपि कति जनाः तु इतोपि अपेक्षमाणाः सन्ति। अवश्यं पश्यामः। धन्यवादः महोदय। धन्यवादः।